त्रिया शार्धमीष्टस्ततां रक्षणार्थं त्वयं रत्नशैले समर्भीभूवा तमुत्साहतो यस्तमाश्चार्यवीरो भजे सत्यनारायणं तं महान्तम् घनश्यामलाङ्गखनच्छ्रीरथाङ्गं चतुर्बाहुदण्डं समीतीनगण्डम् प्रफुल्लाम्बुजाक्षं प्रसन्नाननाब्जं भजे सत्यनारायणं तं महान्तम् वसन्तर्तुकोट्यर्कतेजो विराजं लसन्मन्दहासाति संशोभिताख्यम् बहुस्निग्धपीताम्बरालाङ्कृताङ्गं भजे सत्यनारायणं तं महान्तम् किरीटाङ्गदाद्यैरनैकैरुदारैरलङ्कारजालैरतीवोज्ज्वलाङ्गम् परं भासयन्तं दिशस्वप्रकाशैर्भजे सत्यनारायणं तं महान्तम् सुरज्येष्ठशूलीन्द्रमुख्यैः सुरौघैः चतुष्षष्टिसङ्ख्यैस्तदा सेव्यमानम् महाशान्तरूपं महोदारमाज्यं भजे सत्यनारायणं तं महान्तम् यदा प्रार्थयन्ते वरान्मन्त्रसन्मान् तदैवाहमासु प्रदा सौम्यमोघम् इति प्रीतिभावाद्वहत्कङ्कणं यो भजे सत्यनारायणं तं महान्तम् कृपावत्सलत्वादनन्तैस्तु भद्रैर्गुणैः पूर्णमीड्यं गुरुं चेतनानाम् अकर्तुं च कर्तुं विकर्तुस्तमर्थं भजे सत्यनारायणं तं महान्तम् प्रधानं परं पुरुषं ब्रह्मसंज्ञं जगत्सृष्टिवृद्धिप्रणाशैकहेतुम् तदं तत्पहिर्मज्जसंस्थं च शुद्धं भजे सत्यनारायणं तं महान्तम् इदं त्वष्टकं ये पठन्त्यन्यहन्ते जना सत्यदेवा प्रसादादसङ्ख्या नभीष्टान्न भन्तो जुडिते व्यभूमौ गमिष्यन्ति विष्णोपदं शाश्वतं च नारायणकारुण्यादिमष्टकमुज्जगाम भद्रकं भुवि लिङ्गमान्वयोत्त श्रीवेङ्कटरामदासमुखकुहरात् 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 त्रिया शार्धमीष्टस्ततां रक्षणार्थं त्वयं रत्नशैले समर्भीभूवा तमुत्साहतो यस्तमाश्चार्यवीरो भजे सत्यनारायणं तं महान्तम् घनश्यामलाङ्गखनच्छ्रीरथाङ्गं चतुर्बाहुदण्डं समीतीनगण्डम् प्रफुल्लाम्बुजाक्षं प्रसन्नाननाब्जं भजे सत्यनारायणं तं महान्तम् वसन्तर्तुकोट्यर्कतेजो विराजं लसन्मन्दहासाति संशोभिताख्यम् बहुस्निग्धपीताम्बरालाङ्कृताङ्गं भजे सत्यनारायणं तं महान्तम् किरीटाङ्गदाद्यैरनैकैरुदारैरलङ्कारजालैरतीवोज्ज्वलाङ्गम् परं भासयन्तं दिशस्वप्रकाशैर्भजे सत्यनारायणं तं महान्तम् सुरज्येष्ठशूलीन्द्रमुख्यैः सुरौघैः चतुष्षष्टिसङ्ख्यैस्तदा सेव्यमानम् महाशान्तरूपं महोदारमाज्यं भजे सत्यनारायणं तं महान्तम्
यदा प्रार्थयन्ते वरान् मंत्र सन्मान् तदैवाहमासु प्रदा सौम्यमोघम् इति प्रीति भावाद् वहत् कंकणं यो भजे सत्यनारायणं तं महान्तम् कृपावत्सलत्वादनन्तैस्तु भद्रैर्गुणैः पूर्णमीड्यं गुरुं चेतनानाम् अकर्तुं चकर्तुं विकर्तुस्तमर्थं भजे सत्यनारायणं तं महान्तम् प्रधानं परं पुरुषं ब्रह्मसंज्ञं जगत्सृष्टिवृद्धिप्रणाशैकहेतुम् तदं तत्पहिर्मज्ज संस्थं च शुद्धं भजे सत्यनारायणं तं महान्तम् इदं त्वष्टकं ये पठन्त्यन्यहन्ते जना सत्यदेवा प्रसादादसंख्या नभीष्टान्न भन्तो जुडिते व्यभूमौ गमिष्यन्ति विष्णोपदं शाश्वतं च नारायण कारुण्यादिमष्टकमुज्जगाम भद्रकम् भुवि लिङ्गमान्वयोत्त श्रीवेङ्कटरामदासमुखकुहरात् श्रीवेङ्कटरामदासमुखकुहरात् श्रीवेङ्कटरामदास मुखकुहरा त्रिया सार्धमीष्टस्ततां रक्षणार्थं त्वयं रत्नशैले समर्भीभूवा तमुत्साहतो यस्तमाश्चार्यवीरो भजे सत्यनारायणं तं महान्तम् घनश्यामलाङ्गखनच्छ्रीरथाङ्गं चतुर्बाहुदण्डं समीचीनगण्डम् प्रफुल्लाम्बुजाक्षं प्रसन्नाननाब्जं भजे सत्यनारायणं तं महान्तम् वसन्तर्तुकोट्यर्कतेजो विराजं लसन्मन्दहासाति संशोभितास्यम् बहुस्निग्धपीताम्बरालाङ्कृताङ्गं भजे सत्यनारायणं तं महान्तम् किरीटाङ्गदाद्यैरनैकैरुदारैरलङ्कारजालैरतीवोज्ज्वलाङ्गम् परं भासयन्तं दिशस्वप्रकाशैर्भजे सत्यनारायणं तं महान्तम् सुरज्येष्ठशूलीन्द्रमुख्यैः सुरौघैः चतुष्षष्टिसङ्ख्यैस्तदा सेव्यमानम् महाशान्तरूपं महोदारमाज्यं भजे सत्यनारायणं तं महान्तम् यदा प्रार्थयन्ते वरान् मन्त्रसन्मान् तदैवाहमासु प्रदा सौम्यमोघम् इति प्रीतिभावाद् वहत् कङ्कणं यो भजे सत्यनारायणं तं महान्तम् कृपावत्सलत्वादनन्तैस्तु भद्रैर्गुणैः पूर्णमीड्यं गुरुं चेतनानाम् अकर्तुं चकर्तुं विकर्तुस्तमर्थं भजे सत्यनारायणं तं महान्तम् प्रधानं परं पुरुषं ब्रह्मसंज्ञं जगत्सृष्टिवृद्धिप्रणाशैकहेतुम् तदं तत्पहिर्मज्ज संस्थं च शुद्धं भजे सत्यनारायणं तं महान्तम् इदं त्वष्टकं ये पठन्त्यन्यहन्ते जना सत्यदेवा प्रसादादसंख्या नभीष्टान्न भन्तो जुडिते व्यभूमौ गमिष्यन्ति विष्णोपदं शाश्वतं च नारायण कारुण्यादिमष्टकमुज्जगाम भद्रकम् भुवि लिङ्गमान्वयोत्त श्रीवेङ्कटरामदासमुखकुहरात् श्रीवेङ्कटरामदास
मुखकुहरात् श्री वेंकटरामदास मुखकुहरात्।